सीतापते राम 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 ஏற்கனவே நம்ம 11வது அத்தியாயத்தோட பூர்த்தி பண்ணியிருக்கோம். 8வது ஸ்கந்தம். இப்போ 12வது அத்தியாயம் பாராயணம் பண்ணோம். இந்த பச்சை மிளகா தெரியாமல் அந்த பச்சை மிளகா கஷ்டம். அதுதான் அப்படியே அந்த பச்சை மிளகா தான் அப்படியே தும்பலாக வந்துன்னு இருக்கு. ஜலதோஷம் ரொம்ப கஷ்டமாக இருக்குது. राम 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 पारायण मल्ला श्रीमद् भागवते अष्टमस्कन्धे अदत्वादशाध्यायः श्री बादरायणिर्वाच वृषध्वजो निशम्येदं योषितरूपेण दानवान् मोहयित्वा सुरागणान् हरिस्वामम् अपाययत् वृषमारुह्य गिरिशः सर्वभूतगणैर्वृतः सह देव्या ययो द्रष्टुं यत्रास्ते मधुसूदनः सपाजितो भगवता सादरं सोमय्या भवः सोपविष्टवाचेदं प्रतिपूज्य स्मयन् हरिं. श्री महादेव उवाच देवदेव जगद्व्यापिन्ने जगदीश जगन्मय सर्वेषामपि भावानां त्वमात्मा हेतुरीश्वरः आत्यन्तावस्य यन्मत्यम् इदम् अन्यत् बहिः यदो अव्यवस्थ्यन इदानीं तत्सत्यं ब्रह्म चित्त भवान् तवैव शरणाम्भोजं श्रेयस्कामा निराशिषः विसृज्योपयदः संगं मुनयः समुपासते त्वं ब्रह्म पूर्णम् अमृतं विघ्नमविशोकम् आनन्तमात्रम् अविकारम् अनन्यदन्यत् यस्वस्य हेतुर् उदयस्थिति संयमानम् आत्मस्वरश्च तत्तपेक्षदयानपेक्षः एकस्त्वमेव सत्सत्यत्वयमत्वयं च स्वर्णं कृता कृतमिवेहन्न वस्तुभेदः अज्ञानदस्त्वयि जनिर्विहितो विकल्पो यस्मात् गुणैर्व्यतिकरो निरुपाधिकस्य त्वां ब्रह्म केचित् अवयन्तुत धर्मं येगे परम सदसतः पुरुषं परेशम् अन्य अवयन्ति स्वशक्तियुधं परं त्वां केचिन् महापुरुषम् अव्ययम् आत्मतन्त्रं नाहं परायुर्षयो न मरीचिमुख्य जानन्ति यत्प्रचलितं खलु सत्त्वसर्गः जन्मायया मुषितचेदस ईश दैत्यमर्त्यादयः किमुत सस्मद् अपत्रवृत्ताः. सद्वं समीहितपदः स्थितिजन्मनाशं बोधेहितं च जगतो भवबन्तमोक्षौ वायुर्यदा विशदिकं च चराचराख्यं सर्वं तदात्मगतया अवगमे अवरुन्से अवतार मया दृष्टा रममाणस्य ते गुणैः सोऽहं तत् द्रष्टुमिच्छामि यद्दे योषित् बभुर्धृतं येन सम्मोहिता दैत्यः पायितश्च अमृतं सुराः. तद्दृक्ष्व आयातः परं कौतूहलं हीनः श्रीशुवाच एवमप्यच्युतो विष्णुः भगवान् शूलपाणिनां रहस्य भावगम्भीरं गिरीशं प्रत्यभाषते. शिवहानुवाच कौतूहलाय दैत्यानां योषित्वेषो मया कृतः पश्यता सुरखाद्यानि गते पीयूषभाजने तत्यहं दर्शयिष्यामि तद्दृक्षोः सुरसत्तम आमिनां बहुमन्तव्यं सङ्कल्पप्रभवोदयं. श्रीशुवाच इति ब्रुवाण भगवान् सत्रिमन्तर्दीयत सर्वदश्चार्यश्चक्षुर्भव हस्ते सहोयमया तदा ततशो भवने वरश्रियं विचित्रपुष्पारुणपल्लवद्रुमे विक्रीडितं कन्दुकलीलया रसत् दुकुलपर्यस्तनितम्बमेखलाम् आवर्तनोत्पत्तनकम्बितस्तन प्रकृष्टहारे प्रकृष्टहारोरुबरिः पदे पदे प्रभज्यमाणामिव मत्यतश्चलत् पदप्रभावं नयतिम ततस्ततः दक्षुभ्रमत् कन्दुकचाबलपुरुषं प्रतिक्तधारा यत लोललोचनां स्वकर्णविप्राजित मुण्डलोल्लसत् कपोलनीलालक मण्डितानां श्रदत् दुकूलं कबरिं च विभ्जितां सन्नह्यतं वामकरेण बल्गुना. विनक्नदीम् अन्यकरेण कन्दुकं विमोहयन्तीं जगदात्ममायया तां वीक्षते वै इति कन्दुक लीलयेषत् स्फुटस्मित विसृष्ट कटाक्षमुष्टः श्री प्रेक्षण प्रति
समीक्षण विफलात्मा नात्मानमन्तिक पुमां स्वगणांश्च वेद तस्य खराक्रात् सद् कन्दुको यदा गतो विदूरं तमिळव्रजस्त्रियाः वासससूत्रं लघुः मारुत अहरत् भवस्य देवस्य किलाणपश्यतः एवं दारुश्रापाङ्गिं दर्शनीयं मनोरमां दृष्ट्वा तस्य मनश्चक्रे विसर्जन्त्यं भवत् किल तया अपहृतविज्ञानस्य तत्कृत स्मर विह्वलः भवान्या अपि पश्यन्त्या कथहृस्तत्पदं ययो सा तमायान्तमालोक्य व्यवस्थाव्रीडिता वृषं निलीयमान वृक्षेषु हसन्ति नान्वतिष्ठत् ताम् अन्वगच्छत् भगवान् भवः समुषितेन्द्रियः कामस्य च वशं नीतः करेणमिव योतवः सो अनुव्रज्य अधिवेगेन गृहीत्वा निच्छति मुन्स्त्रियम् केशबन्धौ उपानीय बाहुप्यं परिषस्पजे स्वबहोडा भगवता हरिणा करिणीयता इतस्ततः प्रसुर्बन्ति विप्रकीर्ण शिरोरुह आत्मानं मोषयित्पाङ्ग सुरश्रभभुजान्तरात् तत्र वत्स प्रदृश्यणि माया देव विनिर्मिताः तस्यासु पदवीं वृत्रो विष्णोः अद्भुतकर्मणः प्रत्यपत्यत कामेन वैरिणेव विनिर्जितः अस्यानुदापदो रेतस्कन्दः अमोघरेतसः सुष्मिनो योधपस्यैव वासितात्मनो दावतः यत्र यत्र पतन् मह्यां वेदस्तस्य महात्मनः तानि रूप्यस्य हेम्नश्च क्षेत्राणि आसन्न महीपते सरित्सरसु शैलेषु वनेषु भवनेषु च यत्र क्वचासन् ऋषयस्तत्र सन्निहितो हरः स्कन्यरेतसिरसो अवस्यत् आत्मानं देवमायया जडीकृतं नृपश्रेष्ठ सम्यवर्तत कस्मलात् अदावगतमाहात्म्य आत्मनो जगदात्मनः अवरिज्ञाय वीर्यस्य नमेने तद् अद्भुतं तमविक्लवम् आक्रीडम् आलक्ष्य मधुसूदनः उवाच परमप्रीतो विप्रत् स्वां भौरिषिं धनुम् श्रीभगवानुवाच दृष्ट्यात्वं विपरीतश्रेष्ठ स्वां निष्ठामात्मना स्थितः जन्मे स्त्रीरूपया स्वैरं मोहितो अप्यङ्गमायया को नु मे अधितरेन्मायां प्रशक्तस्तत्र ते पुमान् तां स्तां विसृजते मे भावान् दुस्तराम् अकदात्वभिः सेय गुणमयी माया न त्वाम् अभिभविष्यति मया समेत कारिणः काणुरूपेण भागवशः शिशुवाच एवं बहुधा राजन् श्रीवत्साङ्गेन सत्कृतः आमन्त्रितं परिक्रम्य सगणः स्फालयं ययो आत्मां सबोधं तां मायां भवानि भगवान् भवः संसातुं ऋषिमुख्यानां प्रीत्या आशष्टाद् भारतम् अभिव्यवस्यस्त्वम् अजस्य मायां परशंसा परदेवतायाः अहं कलानां ऋषभो विमुख्ये यया वसो अन्ये किमुदास्फुतन्त्राः यं माम् अपृच्छस्त्वम् उपेत्य योगात् समासहस्रान्त उपारतं वै स एष साक्षात् पुरुषपुराणो न यत्र कालो विशदेन वेदः शिशुवाच इति अभिहितस्ताद विक्रमः साङ्कतन्मनः चन्द्रनिर्मदनेन त्रिदः पृष्ठे महाचलः एतन्मुहुकेत्तयतो अनुशृण्वतो न ऋष्यते जातु समुद्यम क्वचित् यदुत्तमश्लोक गुणानुवर्णनं समस्त संसार परिश्रमा अभहम् असद विषयम् अङ्घ्रिं भावगम्यं प्रपन्नाम् अमृतम् अमरवर्यान्नाशयत् सिन्धुमत्यं कबडि युवतिवेषो मोहयन्य सुरारिं तम् अहम् उपसुतानां कामपूरं नतोऽस्मि। इति श्रीमद्भागवते महापुराणे पारमहंस संहितायाम् अष्टमस्कन्धे शङ्करमोहनं नाम द्वादशाध्यायः। श्री हरे नमः शरण शरण गोपिका जीवन गोविंद गोविंद। जय जानिकांत स्वामी जय जय राम राम। இன்னும் 2 அத்தியாயத்துல இப்போ வாமனாவதார் வரப்போகுது. அருமையான வாமனாவதார் அமிர்த மதம் எழுத்தோடு பூர்த்தி அடைஞ்சிட்டு अथ त्रयोदशाध्यायः। श्रीशुवाच मनुजव्यवसतपुत्र शातते वैदुषतः शब्दः वर्तमानो यस्तत्तपत्यानि मे शृणु इक्ष्वाकुर्नपकश्चैव दृष्टः सर्यादिरेव च हरिष्यन्तनाभागः शब्दमधिष्ठमुच्यते करुषस्य पृषत्रस्य दशम वसुमान् स्मृतः मनोर्वैपथस्यैते
यशपुत्र परन्दव आदित्य बसवरुत्र विश्वेदेव मरुद्गणाः अस्मिन् ऋषभौ राजन् इन्द्रस्तेषां पुरन्दरः कश्यप अत्रि वसिष्ठश्च विश्वामित्राद गौतमः जमदग्निर्भरद्वाज इति सप्तर्षिः स्मृतः अत्रापि भगवज्जन्मः कश्यपात् अदितेर्वाभूत् आदित्यानाम् अवर्जो विष्णुर्वामनरूपतृक् संक्षेपदो अयोक्तानि सप्तमन्वन्तराणि ते भविष्यान्यत वक्ष्यामि विष्णोः शक्त्यान् विधानि च। शक्त्यान् विधानि च विवस्वतश्च दे जाय विश्वकर्म सदैवे संज्ञा छाया च राजन्त्र ये प्राग अभिहिते तव तदीयं वडवामेघे दासं संज्ञा सुदास्त्रयः यमो यमे शात्तदेवश्चायाश्च सुधां शृणु सा वन्निस्तपति कन्या बाध्या संवरणस्य ज्याः शनैश्चरस्तृतीयो अवुत् अश्विनव वडवात्मजो अष्टमे अंतरे आयाते सावर्णिर्भविता मनोः निर्मोह विरजस्काद्याः सावर्णि குருமாவில் பச்சை மிளகா போட்டு அந்த பச்சை மிளகா சாப்பிட்டது போல ஆயிடுச்சு. ஜலதோஷம் இருக்கும் அது. अष्टमंतर आयादे सावर्णी बविदा मधु निर्मुख्य विरजस्काद्याः सावर्णी तले அத்தியாயத்து நடுவில் பேசக்கூடாது. ஆனால் வேறு வழி இல்லை, பேசிதான் இந்த மாதிரி ஆகுது. என்ன பண்ணுறது மேடம்? अष्टमेन्द्र आयादे सावर्णिर्भविता मनोः निर्मोह विरजस्काद्याः सावर्ण्य स्तनयान् नृप तत्र देवासुतमसो विरज अमृतप्रभः तेषां विरोचनसुतो वडिरिन्द्रो भविष्यति। तत्त्वेवं याचमानाय विष्णवे यः परत्रयं परात्तमिन्द्र पदं हित्वा ततः सिद्धिम् अवाप्स्यति। यो असो भगवदभक्तः प्रीतेन सुदले पुनः निवेशिताधिके स्वर्गात् अधुना अस्ते स्वराडिव गालवद्युक्तिमान् रामो द्रोणपुत्र कृपस्तदा ऋष्यशृङ्गपितास्माकं भगवान् बादरायणः इमे सप्तर्षयस्तत्र भविष्यन्ति स्वयोगतः। इदानीम् आसते राजन् स्पेस्प आश्रममण्डले देवगुह्यात् सरस्वत्यां सार्वभौम इति प्रभुः स्थानं पुरन्दरात् कृत्वा बलये दास्यतीश्वरः। नवमो दक्षसावर्णिर्मणुर्वरुण सम्भवः बोधकेतुर् इत्यात्यस्तत्सुधा नृप आरामरिचिं गर्भहत्या देव इन्द्रो अद्भुत स्मृतः। त्रिमत्तु प्रमुखस्तत्र भविष्यन्ति ऋषयस्ततः आयुष्मद अम्बुदारायां ऋषभो भगवत्कला भविदा येन सम्प्राप्तं त्रिलोक्यं वक्ष्यते अद्भुतः। दशम ब्रह्म सावर्णिर्उपश्लोकसुतो महान् तत्सुतः पुरुषेण अत्या आयुष्मत्तु प्रमुखात् तुजः आयुष्मान् सुकृतिः सत्यो जयो मूर्तिस्तदा तुजः सुवासन् अविरुत्ताद्य देवासम्भुः सुरेश्वरः। विश्वक्षेण विसुच्यं तु शम्भो सख्यं हरिष्यते जात संशयन भगवान् गृहे विश्वसुजो विभुः। मणुर्वै धर्म सावर्णे एकादशमे आत्मवान् अनागत सत्सुतश्च सत्यधर्मादयो दश विहङ्गमा कामगमा निर्वाणरुचय सुरः इन्द्रश्च वैतरस्तेषां ऋषयश्चारुणादयः आर्यकस्य सुतस्तत्र धर्मसेदविधि स्मृतः। वैतृतायां हरिरंशस्त्रीलोकीं दारयिष्यति भविदारुत्र सावर्णे राशन्त्वादशमो मनुः देववान् उपदेवश्च देवषष्ठादयः सुधाः
उदधामांच तत्वेन्दुः देवाश्च हरितादिगः ऋषयश्च दवमूर्ति तपस्व्याग्नित्र कादिगः स्वदामाख्यो हरिरंसः साधयिष्यति तन्मनोः अन्तरं सत्यसः सुन्दरतायः सुतो विभुः मनुश्रयोदशो भाव्यो देवसावर्णिरात्मवान् दृष्टसेन विचित्रात्य देवसावर्णि देहजः देवसुकर्मसुत्रामा संज्ञा इन्द्रो दिवस्पतिः निर्मुखतत्त्व तत्सत्यां भविष्यन्ति ऋषयस्तदा देवहोत्रस्य तनयः उपहर्ता दिवस्पतेः योगेश्वरो हरिरंसो बृहत्यां सम्भविष्यति मणुर्वा इन्द्रसावर्णिस् चतुर्दशमयिष्यति गुरुगम्भीर बुद्ध्याद्य इन्द्रसावर्णिविर्यजाः पवित्रश्चाक्षुषा देवः शुचिरिन्द्रो भविष्यति अग्निर्बाहुः शुचिसुतो माहुतात्यस्तपस्विनः सत्रायणस्य सदनयोः बृहद्बाणस्तदा हरिः विधानाय महाराज क्रियादन्तुं विधायिता राजं चतुर्दशैतानि त्रिकालानुगतानि ते प्रोक्तञ्जयभिर्बन्वितः कल्पो युगसाहस्रपर्ययः प्रोक्तञ्जयभिर्मितः कल्पो युगमिदः कल्पो युगसाहस्रपर्ययः। श्री हरि नमः शर्म शर्मः गोविंदा गोविंद गोविंद। अथ चतुर्दशाध्यायः राजवाच मन्वन्तरेषु बहवन् यदा मन्वादयस्ति मे यस्मिन् कर्मणि ये येन नियुक्तस्तत्पथस्मरण मे। ऋषिर्वाच मणवः मणपुत्रस्य मणिगश्च महीपदे इन्द्र सुरागणस्यैव सर्वे पुरुषशासनः ब्रह्मचादिको या कथितः पौरुष्यस्तनयनवो नृव मन्वादयो जगत्यात्रां नयन्त्याभि प्रचोदितः चतुर्युगान्तकारिणः प्रस्तान् श्रुति गणान् यदा तपसा ऋषयो अवस्यन्त्यतो धर्म सनातनः ततो धर्मं चतुष्पादं मणवो हरिणोदितः युक्तः सञ्चारयन् यत्ता स्वे स्वे काले महिं नृप पालयन्ति प्रजापाला यावदन्तं विभागसः यज्ञबाहभुजो देवा ये च तत्रान्विताश्च देहि इन्द्रो भगवता दत्तं त्रैलोक्य श्रियमूर्च्छितां मुञ्चाणपदिलोहस्त्रीन् कामं लोके प्रवर्षति ज्ञानं चाणयुगं ब्रूते हरिसिद्धस्वरूपतृक् ऋषिरूपतर कर्म योगं योगेश रूपतृक् सर्गं प्रजयस्वरूपेण तस्मिन् हन्यात् स्वराट् बभुः कालरूपेण सर्वेषाम् अभावाय पृथग्गुणः स्तूयमानो जनिर्येभिर्माययः नामरूपयः विमोहितात्मभिर्नानादर्शनैर्न च दृश्यते एतत्कल्पविकल्पस्य प्रमाणं परिचित्तितम यत्र बन्वन्तरान्नाहुः चतुर्दश पुराविदः। श्री हरे नमः शर्मः गोविंदा गोविंदा गोविंदा। அருமையான வாமனோதர் சரித்திரம் வலிசக்கரத்துடைய பெருமை எல்லாம் இதில் அருமையாக பிரகாசிக்கும் போது படிக்கலாம். இந்த 15வது அத்தியாயம் 8வது ஸ்கந்தம் 15வது அத்தியாயம் ரொம்ப விசேஷம். பலிசக்கரத்தினுடைய சரித்திரம் பொருளினுடைய பெருமை வாமனோதரத்தினுடைய பெருமை திரிவிக்ரமோதரம் எல்லாம் வரப்போகுது பார்க்கலாம். अथ 15दशाध्यायः राजवाच भले पदत्रयं भूमि कस्मात् हरिरयाच्छते भूत्वेश्वर कृपणवल्लब्धापि भवन्ततम् एतद्वेदितुम् इच्छामो महत् कौतूहलहीनः यज्ञेश्वरस्य पूर्णस्य बन्धनं चाप्यनागसः। श्रीशुवाच पराजितश्रीरासुभिश्च हाविदो हीन्द्रेण राजं पृगुभिः सजीवितः सर्वात्मना तान् अभजन् भृगुन् बलिः शिष्यो महात्मा अर्थनिवेदनेन तम ब्राह्मण मृगप्रियमाण अयाजगन विस्वजिता त्रिनागम जिगीषमाण विधिनाभिशिष्य महाभिषेकेन महानुभावः ततो रथकाञ्चनपट्टणतः अयश्च हर्यस्वतुरङ्गवर्णः तजस्य सम्मेन विराजमानो हुदा सनाता सहभिर्पिष्टात् तनुश्च दिव्यं पुरुडोपणत्वं दोणावरिक्तो कौचश्च दिव्यं पितामहस्तस्य ततो च मालाम् अम्लानपुष्पं जडं च शुक्रः एवं स विप्राजितयोधनात्तैस्तैः कल्पितस्वस्तेनो अध विप्रान् प्रदक्षिणकृत्य कृत प्रणामः प्रह्लादमामन्त्र्य नमश्चकार अतोरुह्य रथं दिव्यं भृगुदत्तं महारथः सुश्रुक्तरो अधसन्नह्य दन्भिगत्के धृतेषधिः हेमाङ्गतरसद्बाहुः स्फुरन्मकरकुण्डलः रजाजगतमारुढः तुल्यस्तैव हव्यपाट्ये तुल्यस्पर्जबलश्रीभिः स्पयोदतैत्यद्यूतभिः विपद्भिरिपकं दृग्भिः दहद्भिः परिदीनिव हृदविकर्षन्महदीम् आसुरिमत्कजनीं विभुः अयाविन्द्रपुरीन्द्रस्फुर्तं कम्पयन्नविरोधसि रम्यम् उपवनोद्यानैः श्रीमद्भिर्नन्दनादिभिः पूजद्भिः कमितनैः
कायन्मत्त मधुव्रति प्रबाल फल पुष्पोरु बार शाखा अमरत्रमिहि हंस सारस चक्राक्व कारण्डव गुलाः अलिन्द्रियत्र क्रीडन्ते प्रमदः स्वरसेविताः आकाश गंगया देव्या अद्भुतां परिगबोधया प्राकारेण अग्निवर्णेन साटालेन उन्नतेन च रुक्मभट्ट खबाडश्च द्वारहि स्फटिक गोबर्हि जुष्टं विभक्त प्रपदां विश्वकर्म विनिर्मितां सभा चत्वरत्याढ्यां यमननिर्पुतैर्युतां शृङ्गारिकैर्मणिमयैर्वज्रविक्रमवेदिभिः यत्र नित्यवयोरुपः श्यामवरजश्वाससः भ्राजन्ति रूपवर्णार्यो ह्यर्चिभिर्नैव वह्नयः सुरस्त्रिकेशविप्रष्ट नवसौगन्तिकसृजां यत्र मोदमुपादाय मार्ग आवादि मार्दः हेम चालक्ष निर्गच्छत् धूमेन अकुरुकन्तिना पाण्डुरेण प्रतिच्छन्नं मार्गे यान्ति सुरप्रियः मुक्ताविधनिर्मणिहेम केतुभिः नानापदाः बलभिरावृतां शिखिण्डपारावद पृङ्कणादितां वैमानिकस्त्री कलिकीतमङ्गलां मृदङ्गसङ्गाणकतुन्दुभिः स्वनिः सदालवीना मरजष्टिवेणुभिः प्रत्यसवाद्य उपवेदकीतकीर्मणोरमां स्वप्रभया चितप्रभां यान व्रजन्त आदर्मिष्टः कला बोधत्रः षडः मारणः कामनलुप्तः येभिर्हीनो व्रजन्ते तां देवदानं स वरुदिनी पतिर्बहि समन्ता तुरुदे पृदञ्जया आचार्य दत्तम जलदम महास्वनं तत्त्वं प्रयुञ्चन् वयमिन्द्रयोषितां भगवस्तमभिप्रेत्य बलिः परममुद्यमं सर्वदेव खनोपेदः कुरुमेदतुवाचः भगवन्नित्यमो भूयान बलिर्नः पूर्ववैरिणः आविशक्यमिमं वन्दे केनासिद्धेजसोर्जितः नैनं कश्चित् गुदो वाभे प्रतिव्योढमधीश्वरः पिबन्निव मोहेनितं लिहन्निव दिशो दश दहन्निव दिशो दृक्भिः संवर्तक्निर्बोध्यतः ब्रूहि कारणमेदस्य दुर्जसत्त्वस्य मत्रिभुः ओजसः बलं तेजो यद एतत् समुद्यमः कुरुर्वाच जानामि महवन् शत्रुर् उन्नरेदस्य कारणं शिष्याय उपप्रदं तेजः भृगुब्रह्मपादिभिः पपत्युदा भवान् वापि वर्जयित्वेश्वरं हरिम नाशशक्तो पुरस्तादं कृतं तस्य यदा जनः तस्मान्नलयमुत्सृज्यः यूयं सर्वे त्रिविष्टवं यादकालं प्रतीक्षन्तो यद शत्रुर्विपर्ययः एष विप्रबलोदर्कः सम्प्रयोजित विक्रमः देशां एव अपमानेन सानुबन्तो विनक्ष्यति एवं सुमन्त्रितास्ते गुणार्थः अनुदर्शिना यत्वा त्रैविष्टवं जग्मुर्गीर्वाणः आमरूपिण देवेष्पद निलीनेषु बलिर्वैरोचन पुरीं देवदानीम् अधिष्ठाय वसं निन्द्य जगत्त्रयं तं विश्वजैनं शिष्यं भृगवः शिष्यवत्सलः सतेन अयमेदानम् अनुव्रतम् अयाचयन् अधस्तदनुभावेन भवनत्रय विश्वधाम कीर्तिं दक्षविधर्मणः सरे च उडुराडिव बुभुजच्च श्रियं श्रुतं त्रिदेवोपलम्पितां तदकृत्यमिवात्मानं मन्यमाण महामनाः श्री हरे नमः शरणु षण्मुख गोपिकार्जुन गोविंद गोविंद अथ षोडशाध्यायः शेषोवाच एवं पुत्रेषु नष्टेषु देवमातादितिस्तथा हृदे क्रैविष्टभे शेषोवाच एवं पुत्रेषु नष्टेषु देवमातादितिस्तथा हृदे त्रिविष्टभे तैत्यः पर्यतप्यानादवत्ते एकदा कश्यपस्तस्य आश्रमं भगवान् निरुत्सवो निरानन्दं समदे व्रतश्चरात् स भक्तिदीनवदनाम कृदासन परिग्रहः सवाजितो यदा न्यायमिदमाह गुरुत्वः आप्यपुत्रो न विप्राणं भद्रे लोके अधुना आकृतं न धर्मस्य न लोकस्य मृत्युश्चन्दानुवर्तिनः अभिवाकुशलं व्यञ्चित् गृहेषु गृहमेदिनी धर्मस्यार्थस्य कामस्य यत्र योः ह्ययोगिनाम् अभिवादितयो अप्यत्य कुटुम्बासक्तया त्वया गृहतपूजिता यादः प्रत्युद्धानेन वा क्वचित् गृहेषु येषु अदितयो नार्चिता सरलेर्वि यदि निर्यान्ति ते नूनं पेरुराजगृहोपमः अप्यक्नयस्तु वेलायां न हुदा अविशासते त्वयद्विघ्नधिया भद्रे पुरोषिते मयि कर्कचित् यद्भोजया कामदुःखान् जहाति लोकान् गृहान्वितः ब्राह्मण अग्निश्च वै विष्णुः सर्वदेवात्मनो मुखम् अभि सर्वे कुशलिनस्तव पुत्र मनस्विनी रक्षयास्मस्तमात्मानं भक्त्या रक्षणेरहम् अधिद्रुवाच भक्तं सुजगावां ब्रह्मन् धर्मस्यास्य जनस्य च त्रिवर्गस्य परं क्षेत्रं गृहमेदिं गृहाहिमे अग्नियादितयो वृत्त्या भिक्षवये च लिप्सवः सर्वं भगवद् ब्रह्मन् अनुध्यानान्
दृश्यति पूर्णमे भगवान् कामः न सम्पद्येत मानसः यस्य भवान् प्रजात्यक्ष एवं धर्मं प्रभाषते तवैव मारीच मन शरीरजः प्रजा इमा सत्वरजस्तमोजसः समो भवस्तासु आसुरादिषु प्रभो तथापि भक्तं भजते महेश्वरः तस्मादेश भजन्त्यामे श्रेयश्चिन्तय सुव्रता हृदश्रिय हृदस्थान सबद्धि पाहिन प्रभो फलिर्विभासिता साहं मग्नाभ्यसन सागरे ऐश्वर्यं श्रेयसस्थानं हृदानि प्रबलिर्मम यदा तानि पुनः साधु यदा तानि पुनः साधु प्रवृत्तिरन् ममात्मजाः तदा विदेहि कल्याणं दिया कल्याणकृत्तम शिशुवाच एवम् अप्यतिदा आदित्या हस्तमाह स्मयन्निव अहो माया बलं विष्णुः स्नेहपत्तमिदं जगत् क्वदेह भौतिक अनात्मा क्वचात्मा प्रकृते परः कस्य के परिपुत्रात्यः मोह एव हि कारणं उपदिष्टस्थ पुरुषं भगवन्तं जनार्दनं सर्वभूतगुहावासं वासुदेवं जगत्कुरुम स विदास्यति ते कामान् हरिद्येनानुकम्पनः अमोघ भगवद्भक्ति नेदलेति मतिर्मम अदिर्वाच केन वेदना ब्रह्मन् उपस्थास्य जगत्पतिम् यदा मे सत्यसङ्कल्पो विदत्यादस्य मनोरथम् आदिशत्वं तजश्रेष्ठवेदं तत् उपधावनम् आशुदुष्यति मे देवः सीदन्त्य सखपुत्रगैः कश्यपवाच एतद् भगवान् पृष्टः प्रजाकामस्य पद्मजः कश्यपवाच एतद् भगवान् पृष्टः प्रजाकामस्य पद्मजः यदा हते प्रवक्ष्यामि व्रतं केशवदोषणं फाल्गुणस्यामले भक्षे त्वादशः पयोव्रतः अर्चयेत् अरविन्दाक्षं भक्त्या परमयान्वितः शनिवाल्यामृत आलिप्य स्नायात् कोडविधिर्नया यद्लप्येद वै स्रोतस्येदं मन्त्रमुदीरयेत् तं देवी आदिवराहेण रसायः स्थानमुच्यत पुत्रदासि नमस्तुभ्यं पाप्मानं मे प्रणाशयामि निर्वर्तितात्मनियमो देवमर्चेत् समाहितः अर्चायं स्तण्डले सूर्ये जले बह्नौ पुरावपि नमस्तुभ्यं भगवते पुरुषाय महीयसे सर्वभूतनिवासाय वासुदेवाय साक्षिणे नमो अव्यक्ताय सूक्ष्माय प्रधानपुरुषाय च चतुर्विंशतिगुणज्ञाय गुणसङ्ख्यान हेतवे नमो त्रिशिष्णे त्रिपदे चतुर्शङ्काय तन्दवे शब्दहस्ताय यज्ञाय त्रयविद्यात्मने नमः नमः शिवाय रुद्राय नमः शक्तिधराय च सर्वविद्याधिपतये भूतानं पतये नमः नमो हिरण्यगर्भाय प्राणाय जगदात्मने योगेश्वर्य शरीराय नमस्ते योगहेतवे नमस्ते आदिदेवाय साक्षिभूताय ते नमः नारायणाय ऋषिये नाराय हरये नमः नमो मरगतश्याम वपुषे अधिगतश्रिये केशवाय नमस्तुभ्यं नमस्ते पीतवाससे सर्वं वरद वरेण्यवर्ध सभा अधस्ते सेदिरः पादरेणुमुपासते अन्ववर्तन्त यं देवः शिष्य तत्पादपद्मयोः स्पृह्यन्त इमां मोदं भगवान् मे प्रसिद्धतम एतन्मन्त्रे ऋषिकेशम् आवाहन पुरस्कृतम् अर्चयत् सत्यया युक्तः पाथ्योपस्पर्शनादिभिः अर्चयित्वा कन्दमार्गात् पयसा स्नवयति विमुमं वस्त्रोपवेदाभरण वाक्योपस्पर्शनैस्ततः कन्दधूपादिभिश्चार्चयत् द्वादशाक्षरविद्या सुदं पयसि वैवेद्यं शाल्यन्नं विभवे सदे ससद्भिः सगुणं तत्त्वा जुहुयानं मूढविद्यया निवेदितं तद्भक्ताय तत्तद्वंशितवा स्वयं तत्त्वा आचमनम् अर्चित्वा ताम्बूलं च निवेदयेत् जपेत अष्टोत्तर शतमस्तु वेदस्तुतिभिः प्रभुं कृत्वा प्रदक्षिणं भूमौ प्रणमेत् दण्डवन्मुदा कृत्वा सरसि तच्छेषां देवमुत्पासयेत् ततः स्वयवरान्न भोजयेत् विप्रन् पायसेन यथोचितं पुञ्चेदतैरणज्ञातः शेषश्रेष्ठः समाजितः ब्रह्मचर्याद तत्रात्यां स्वबोधे व्रतमे अहनि स्नादसचर्यदोक्तेन वेदिना सुसमाहितः पयसा स्नापयित्वा अर्चयत् यावत् प्रदसमापणम् पयोवक्षो व्रतमिदम् शरत् विष्णु अर्चनातृतः पूर्ववर्च जिह्यादग्निं ब्राह्मणश्चापि भोजयेत् एवं तहरः कुर्यात् द्वादशः पयोव्रतः हरेराराधनं होमम् अर्पणम् ध्वजतर्पणं प्रतिपद्यनम् आरभ्य यावत् शुक्लत्रयोदशी ब्रह्मचर्यम् अधस्वप्नं स्नानं त्रिश्रवणं चरेत् वर्जयेत् सदा लाभं वहन् उच्चावचं सदा अहिंसा सर्वभूतानां वासुदेव परायणः त्रयोदश्यामदो विष्णुः स्तवनं पञ्चहेर्विभोः हारयच्छस्त्रदृष्टेन
विधिना विधिको विधे पूजां च महतिं कुर्यात् वित्तशाट्य विवर्जितः चरुं निरूप्य पयसे विष्टाय विष्णवे सुदेन ध्यान पुरुषं यजेदस्य समाहितः नैवेद्यं चादि गुणवत्ते तत्यात् पुरुषदुष्टितं आचार्यं ज्ञानसम्पन्नं वस्त्राभरणतेन विहि दोषयत् ऋत्विजश्चैव तद्वित्याराधनं हरेः भोजयित्वानुगुणवतः सदन्नेन शुचिस्मिते अन्यस्य ब्राह्मणं शक्त्या येष तत्र समागतः तक्षणं गुरवे दत्यत् ऋत्विभ्यश्च तदर्हतः अन्नात्येन अस्मभागंश्च प्रणयेत् समुपागतान् भक्तवत्सुश्च सर्वेषु दीनान्तकृपणेषु च विष्णुस्तत्त्वप्रेरणं वित्तान् मुञ्चेत सकपन्तभिः नृत्यवादित्रगीतश्च स्तुतिभिः स्वस्तिवाचकैः कारयेत् कथाभिश्च नृभोजं भगवतो अनुभवम् एतत्पयोव्रतं नाम पुरुषाराधनं परम पितामहेनाभिहितं मया देहे समुदाहृतं तं चारेण महाबाह्ये सम्यक् चिर्णेन केशवम् आत्मना शुद्धपापेन नेतात्मा भजाव्ययम् अयं वै सर्वयज्ञाख्यः सर्वव्रतम् इति स्मृतं तवत्सारमिदं पत्रे दानं च स्वरदर्पणं दयेव नियमः साक्षात् एव च दयोत्तमः तपो दानं व्रतं